शनि कवच एक बहुत ही शक्तिशाली महारक्षा कवच है। इस कवच के पाठ से शनि ग्रह की सभी पीड़ाएं दूर होती है। शनि की साढ़े साती, पितृदोष और महादशा, इन सभी से रक्षा होती है। अस्य श्री शनैश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषि अनुष्टुप् छन्दः शनैश्चरो देवता शीं शक्ति शूंकीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महतीं कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्सथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यहि न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽस्ति वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुराणि द्वादशाष्टमजन्मस्थदोषान्नाशायते सदा जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु इति श्रीब्रह्माण्डपुराणे ब्रह्म नारद संवादे शनैश्चर कवचं सम्पूर्णम् अस्य श्री शनैश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शीं शक्तिः शूंकीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः
किरीटी गृध्रस्थितस्त्रास करो धनुष्मान चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महति कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चर पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्सथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथायि उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽस्ति वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान्नाशायते सदा जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु इति श्रीब्रह्माण्डपुराणे ब्रह्म नारदसंवादे शनैश्चरकवचं सम्पूर्णम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यपऋषभोर्षि अनुष्टुप् शनैश्चरो देवता ऋषिशक्ति शूकिलकं वो शनैश्चर प्रीत्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुज सूर्यसुत प्रसन्नः सदा मम स्याद्वरद प्रशान्तः शृणुध्वं ऋषयत्सर्वे शनिपीडाहरं महत्ति कवचं शनिराजस्य सौरेरिदमनुत्तमं दूजे कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं
शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकं दे। ॐ श्री शनैश्चर पातु भालं मे सूर्यनन्दन हि। नेत्रे छायात्मज पातु पातु कर्णौ यमानुजः। नासां वैवस्वत पातु मुखं मे भास्करः सदाय। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्सथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथायि। उरु ममान्तकः पातु यमो जानुयुगं तथायि। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलई। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यै। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽस्पि वायि। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनितुजय। अष्टमस्थे सूर्यसुते व्ययजन्मद्वितीयगेयी। कवचं पठतो नित्यं न पीडा जायते त्वचित् भूजरो। इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुरायि। द्वादशाष्टमजन्मस्थदोषान् नाशायते सदायि। जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनैश्चरकवचं सम्पूर्णम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यपऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता श्रीशक्तिः। शूकिलकं दूषणैश्चरप्रीत्यर्थं जपे विनियोगः। नीलाम्बरो नीलवपुकिरीटी गृध्रस्थितस्त्रासकरो धनुष्माना। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः भू। शृणुत्वं ऋषयः सर्वे शनिपीडाहरं महत्ति। कवचं शनिराजस्य सौरेरिदमनुत्तमं वो। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकं वो। श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासं वैवस्वतः पातु मुखं मे भास्कर सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः।
स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदै वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्सथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यै न तस्य जायते पीडा प्रीतो भवति सूर्यज व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽस्पि वायि कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः पूरजुदु अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित्तूरचुदु इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुरायि द्वादशाष्टमजन्मस्थदोषान्नाशायते सदायि जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनैश्चरकवचं सम्पूर्णम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शीं शक्तिः शूङ्कीलकम् शनैश्चरप्रीत्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महति कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चर पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुज स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्सथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथायि उरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन
कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽस्ति वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थदोषा नाशायते सदा जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु इति श्रीब्रह्माण्डपुराणे ब्रह्म नारदसंवादे शनैश्चरकवचं सम्पूर्णम्। तो ऐसे में जातक को शनि कवच का पाठ करना अत्यंत लाभकारी होता है। किसी भी जातक की कुंडली में शनि की महादशा या साढ़े साती नुकसान दे रही हो, जिस कारण से जीवन में जातक के अत्यंत दुख, दरिद्रता और कष्ट सहने पड़ रहे हैं और धन की कमी, व्यापार में लगातार हानि होती है,